ततो युद्धपरिश्रान्तं समरे चिन्तया स्थितं रावणं चाग्रतो दृष्ट्या युद्धाय समुपस्थितं दैवतैश्च समागम्य द्रष्टुमभ्यागतोरणम् उपगम्य ब्रवीद्राममगस्त्यो भगवान् ऋषि अगस्त्य उवाच राम राम महाबाहो शृणु गुह्यं सनातनं येन सर्वा नरीन् वत्स समरे विजयिष्यसि आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जयावहं जपे नित्यमक्षय्यं परमं शुभं सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनमायुर्वर्धनमुत्तमं रश्मिमन्तं समुज्जन्तं देवासुरनमस्कृतं पूजयस्व विभस्वन्तं भास्करं भुवनेश्वरं सर्वदेवात्मको हेषा तेजस्वी रश्मिभावन एष देवासुरगणान् लोकान् पाति गभस्तिभिः एष ब्रह्मा च विष्णुश्च शिवस्कन्दः प्रजापति महेन्द्रो दनदः कालो यमः सोमो ह्यपाम्पति पितरो वसवः साज्या ह्यश्विनौ मरुतो मम वायुर्वह्निः प्रजा प्राणा ऋतुकर्ता प्रभाकर आदित्यः सविता सूर्यः खगः पूषा गभस्तिमान् सुवर्णसदृशो भानुः स्वर्णरेता दिवाकर हरिदस्वः सहस्राक्षी सप्तसप्तिर्मरीचिमान् तिमिरोन्मदनः शम्भुस्त्वष्टा मार्ताण्डांशुमान् हिरण्यगर्भः शिशिरस्तपनो भास्करो रवि अग्निगर्भोदितेः पुत्रः शङ्खः शिशिरनाशनः व्योमनादस्तमो वेदी ऋग्यजुस्सामपारगः घनवृष्टिरपां मित्रो विन्ध्यवीधिप्लवङ्गमः आतपी मण्डली मृत्युः पिङ्गलः सर्वतापनः रविर्विश्वो महातेजो रक्तः सर्वभवोद्भवः नक्षत्रग्रहतारानामधिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मन्नमोऽस्तु ते नमः पूर्वाय गिरये पश्चिमायाद्रये नमः ज्योतिर्गणानां पतये दिनाधिपतये नमः जयाय जयभद्राय हर्यस्वाय नमो नमः नमो नमः सहस्रांशो आदित्याय नमो नमः नम उग्राय वीराय सारंगाय नमो नमः नमः पद्मप्रबोधाय मार्ताण्डाय नमो नमः ब्रह्मेशानाच्युतेशाय सूर्यायादित्यवच्यसे भास्वते सर्वभक्षाय रौद्राय वपुषे नमः तमोघ्नाय हिमघ्नाय शत्रुघ्नाय मितात्मने कृतघ्नघ्नाय देवाय ज्योतिषां पतये नमः तप्तचामीकराभाय वह्नये विश्वकर्मणे नमस्तमोभिनिघ्नाय रवये लोकसाक्षिणे नाशयत्येष वैभूतं तदैव सृजति प्रभो पायत्येष तपत्येष वर्षत्येष गभस्तिभिः एष सुप्तेषु जागर्ति भूतेषु परिनिष्ठितः एष चैवाग्निहोत्रं च फलं चैवाग्निहोत्रिणाम् वेदाश्च क्रतवश्चैव क्रतूनां फलमेव च यानि कृत्यानि लोकेषु सर्वयेषु रविः प्रभो येन मापस्सु कृच्छ्रेषु कान्तारेषु भयेषु च कीर्तयन् पुरुषः कश्चिन्नावसीदति राघव पूजयस्वैनमेकाग्रो देवदेवं जगत्पतिं एतत् त्रिगुणितं जप्त्या युद्धेषु विजयिष्यसि
अस्मिन् क्षणे महाबाहो रावणं त्वं वदिष्यसि एवमुक्त्या तदागस्त्यो जगाम च यदा गतम् एतच्छ्रुत्वा महातेजा नष्टशोको भवत्तदा धारयामास सुप्रीतो राघवः प्रियतात्मवान् आदित्यं प्रेक्ष्य जप्त्वा तु परं हर्षमवाप्तनवान् त्रिराचम्य शुचिर्भूत्वा धनुरादाय वीर्यवान् रावणं प्रेक्ष्य हृष्टात्मा युद्धाय समुपागमत् सर्वयत्नेन महता वदे तस्य द्रुतोऽभवत् अदरविरवदन्निरीक्ष्य रामं मुदितमनः परमं प्रहृष्यमानः निशिचरपति संक्षयं विदित्वा सुरगणमध्यगतो वचस्त्वरेति।